व्याख्या व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फुटिरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतभृषदैरंशवत्प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। मान्याः संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः समेऽपि सहृदयः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। वृद्धि रादैच इति सूत्रं यावत् व्याख्यानं पूर्वम् अभवत् अनन्तरं यद्यपि इको गुणवृद्धि इति सूत्रस्य व्याख्यानं किञ्चित् सञ्जातं किन्तु यन्त्रदोषवशात् तद्व्याख्यानं बहुत्र त्रुटितमासीत् इति कृत्वा अद्यतः पुनः इको गुणवृद्धि सूत्रादेव महाभाष्यव्याख्यानम् आरभ्यते। अत्र विचारणीयः विषयः वर्तते यत् वृद्धिरादैच इति सूत्रस्य अनन्तरम् अदेङ्गुणः इति सूत्रं वर्तते, अनन्तरम् इको गुणवृद्धि इति सूत्रं वर्तते। तत्र अदेङ्गुणः इति सूत्रस्य व्याख्यानं भगवता भाष्यकारेण कथं न विहितम् इति तावत् काचन जिज्ञासा समुदेति। तत्र विचारणीयः विषयः वर्तते अदेङ्गुणः इति सूत्रम् अत्र व्याख्यानाय चेत् भवेत् तर्हि तस्य कथं भूतं व्याख्यानं भवेत्। तत्र यतो हि वृद्धिरादिति सूत्रे यः प्रथमः विचारः सञ्जातः स वर्तते यत् अत्र एतस्मिन् सूत्रे समासविषये शङ्का वृद्धिरादैच इत्यत्र भसंज्ञा कथं न भवति एवं विषयः समागतः, तर्हि सः विषयः अत्र नास्ति। अदेङ्गुणः इत्यत्र एवं भूतं किमपि स्वरूपं नास्ति यत्र एतादृशः विचारः अत्र आगच्छेत्। अपि च अत्र द्वितीयः विचारः सञ्जातः यत् किं पुनः तद्भावितग्रहणं वृद्धिरित्येवं ये अकारैकारौकारः भाव्यन्ते तेषां ग्रहण आहुष्यत आदेशमात्रस्य अयं विचारः सञ्जातः। एवमेव द्वितीयः विचारः सञ्जातः अत्र संज्ञाधिकारः करणीयः। तृतीयः विचारः सञ्जातः अत्र संज्ञासंज्ञी विषये तत्र विचारः। अनन्तरम् अत्र वृद्धि शब्दस्य पूर्वं यः व्यवहारः वर्तते तत्र विचारः सञ्जातः। अत्र संज्ञाधिकार विषये यः विचारः सोऽपि अत्रापि भवितुमर्हति। अथ च किं पुनर्तद्भावितग्रहणम् इत्यपि अयं विचारः अत्रापि भवितुमर्हति। एवमेव तत्र सः विचारः अत्र कथं न कृतः वर्तते। अनन्तरं यः विचारः सञ्जातः अत्र यत् अत्र तपर्करणविषये सोऽपि विचारः अत्र न कृतः वर्तते। एवं भूताः तत्र विचाराः ये वृद्धिरादैच सूत्रे विहिताः ते विचाराः वृद्धि तत्र अदेङ्गुणः इति सूत्रेपि भवितुमर्हन्ति। ते कथं न जाताः इति प्रश्नः भवति।
भगवता भाष्यकारस्य एषा शैली वर्तते। यः विचारः पूर्वं कृतः भवति तस्य विषये पुनः भाष्यकारः नैव विचारयति। अत्र तद्भावित ग्रहण विषये यः विचारः वृद्धिरादैच सूत्रे विहितः तस्य सम्यक् समाधानं तत्र विहितम्। अतः अदेङ्गुणः इति सूत्रे तस्य विचारस्य आवश्यकता नास्ति। एवं संज्ञाधिकार विषयेपि तादृश विचारस्य आवश्यकता नास्ति। तथैव अत्र तपरकरणे विषयेपि तादृश विचारस्य आवश्यकता नास्ति। यतोहि तपरकरणे विषयेपि ये विचाराः तत्र कृताः सन्ति, यच्च उत्तरं तत्र दत्तं वर्तते तदेव उत्तरम् अत्रापि स्यात्। अतः पुनः एतेषां प्रश्नानाम् उपस्थापनम् अनन्तरं समाधानं यत् स्यात् तदपिष्टपेषणवत् एव भवेत्। अस्माद्धेतोः अदेङ्गुणः इति सूत्रविषये भगवता भाष्यकारेण तादृशाः ते विचाराः अत्र न कृताः सन्ति इति एतस्य समाधानं वक्तुं शक्यते। अधुना इको गुणवृद्धि इति सूत्रविषये वयं विचारयामः। इको गुणवृद्धि इति सूत्रं परिभाषासूत्रं वर्तते। यत्र एतस्य विषयः भवति परिभाषा विषये सामान्य रूपेण परिभाषायाः लक्षणं यद्यपि तत्र अनेकानि लक्षणानि सन्ति, किन्तु अत्र सामान्यं यत् लक्षणं सर्वैः स्वीक्रियते अनियमे नियमकारिणी परिभाषा। एवं रूपेण अत्र नियमनं भवति। नियमनं च प्रायः विधिसूत्राणां भवति। कदाचित् अन्यानि सूत्राण्यपि तत्र तेषामपि सहायार्थं तथा क्रियते, किन्तु तन् अत्यैव न्यूनानि सन्ति। प्रायः तत्र विधिशास्त्राणामेव संस्कारः भवति परिभाषासूत्रैः। अत्रापि तथैव वर्तते। अत्र प्रश्नः भवति इको गुणवृद्धि इति सूत्रे इग्रहणं किमर्थम्? अत्र अयं प्रश्नः कथं भवति? किमर्थम् इग्रहणं किमर्थम् इति प्रश्नः भगवतः भाष्यकारस्य वर्तते इति तावत् विचारणीयं। चेत् अत्र इक् न स्यात् तर्हि इगभावे कः अर्थः एतस्य स्यात्? तस्य अर्थसम्प्राप्तिः कया रीत्या स्यात् येन इग्रहणाभावेपि तत्तानि तानि कार्याणि सिद्धानि स्युः इत्येवं पूर्वं विचारः करणीयः। यतो हि गुणसंज्ञा या भवति, वृद्धिसंज्ञा च या भवति, सा अचाम् एव भवति। वृद्धिरादैः इति सूत्रेण आत् ऐ औ एतेषां वर्णानाम् अचाम् वृद्धिसंज्ञा भवति। अत् ए ओ एतेषां वर्णानां गुणसंज्ञा भवति। एतेषां यत्र विधानं स्यात् गुणपदेन वृद्धिपदेन तत्र स्वतः एव अचः स्थाने एव एतेषां विधानं स्यात्। पुनः तत्र इग्रहणस्य आवश्यकता नास्ति इति मत्वा तादृशः विचारः अत्र आगतः। अतएव भगवान् भाष्यकारः तत्र अच विषयस्य सत्त्वात् अचः ग्रहणं स्वयमेव स्यात्, पुनः इग्रहणम् आवश्यकं नास्ति। पुनः इग्रहणस्य का आवश्यकता? अतएव इग्रहणं किमर्थम् इत्येवं भूतः प्रश्नः अत्र गृहीतः वर्तते। पुनः तत्र एतस्य इग्रहणस्य विषये वार्तिककारः कात्यायनः तत्र प्रयोजनम् अत्र उपस्थापयति। इग्रहणम् आत् संध्यक्षर व्यंजन निवृत्त्यर्थम् इति तत्र प्रयोजनत्रयम् अत्र उपस्थापितम्। आत्निवृत्त्यर्थं, संध्यक्षर निवृत्त्यर्थं, व्यंजन निवृत्त्यर्थम्। अतएव अत्र
भगवान भाष्यकारः एतद् वार्तिकं व्याख्याति इग्रहणं क्रियते किं प्रयोजनम् आकार निवृत्त्यर्थं संध्यक्षर निवृत्त्यर्थं व्यंजन निवृत्त्यर्थम्। अत्र आकार निवृत्त्यर्थं कथं भवति, संध्यक्षर निवृत्त्यर्थं कथं भवति, व्यंजन निवृत्त्यर्थं कथं भवति तावत् विचार्यते। आकार निवृत्त्यर्थं तावत् याता वाता आकारस्य गुणः प्राप्नोति, ग्रहणान् न भवति। यथा अत्र या प्रापणे धातुः वा गतिगन्धनयो धातुः, अत्र णवुल् त्रिचौ इति सूत्रेण अत्र त्रिच् प्रत्ययः भवति। तेन यात्री वात्री इत्यवस्थायां त्रि इति प्रत्ययस्य अर्धात्मकं शेषः इति सूत्रेण अर्धात्मक संज्ञा भवति। अनन्तरं या इत्यस्य वा इत्यस्य त्रि इति प्रत्यये परे यस्मात् प्रत्यय विधिस्तदादि प्रत्ययङ् इति सूत्रेण अंग संज्ञायाः सत्वात्, यतो हि अत्र अंगस्य इत्यधिकारः वर्तते, तेन अत्र अंग संज्ञकस्य या इत्यस्य वा इत्यस्य च सार्धधातुके त्रि परे अत्र गुणः स्यात्। अलुन्त्यस्थिति सहायतया अत्र आकारस्य गुणः स्यात्। गुणे सति अत्र ह्रस्वः भवेत्। तेन य त्रि व त्रि इत्यवस्थायां स्वादिकार्ये कृते सति यता वता इति रूपं स्यात्, न तु याता वाता इति। तादृशं रूपं न भवेत्, याता वाता इत्येव रूपं स्यात्। एतदर्थम् अत्र इग्रहणं कृतं वर्तते इति भगवता भाष्यकारेण समाहितम्। अतएव कथयति इग्रहणान् न भवति। यतो हि यदा इकः गुणवृद्धिः भवति, अत्र इकः अभावात् अत्र गुणवृद्धिः न भवतः, अत्र गुणः न भवति। संध्यक्षर निवृत्त्यर्थम्, संध्यक्षर निवृत्त्यर्थम् अर्थात् यत्र ग्लायति म्लायति स संध्यक्षरस्य गुणः प्राप्नोति, ग्रहणान् न भवति। अत्रापि तथैव वर्तते। ग्लै हर्षक्षये म्लै म्लाने इति धातु, तस्मात् लट् लकारः प्रथम पुरुषैकवचने तिप्रत्ययः ग्लैति म्लैति इति भवति। सार्वधातुक संज्ञायां जातायां कर्तरि शप् इति सूत्रेण शप् प्रत्यये सति अत्र ग्लै आति म्लै आति इत्यवस्थायाम् एचो यवायावः इति सूत्रेण आयादेशे सति ग्लायति म्लायत् इति रूपं भवति। पश्यन्तु तावत् अत्र शपः सार्वधातुकत्वात् अत्र सार्वधातुकार्धातुकयोः इति सूत्रेण अत्रापि अत्र अंगस्य ग्लै इत्यस्य म्लै इत्यस्य सार्वधातुकार्धातुकयोः इति सूत्र गुणे सति तत्र गुणः आन्तरतम्यात् अत्र एकारः गुणः स्यात् ऐकारस्य स्थाने। तेन ग्लयति म्लयति इति रूपं स्यात्, ग्लायति म्लायति इति रूपं न भवेत्। एवं तत्र अतएव अत्र इग्रहणं क्रियते। इग्रहणात् अत्र इकः अभावात् गुणः न भवति इति कृत्वा अत्र ग्लायति म्लायति इति रूपे सिद्ध्यतः। एवमेव व्यंजन निवृत्त्यर्थम् अत्र उम्भिता उम्भितम् उम्भितव्यम् इति त्रीणि प्रयोजनानि अत्र दत्तानि सन्ति। अत्र उभि धातुः भवति। तस्मात् धातोः यदा त्रिच् प्रत्ययः क्रियते, तुमुन् प्रत्ययः क्रियते, तव्यत् प्रत्ययः क्रियते, एतेषां प्रत्ययानाम् आर्धातुक संज्ञा भवति। उम्भित्री उम्भितुम् उम्भितव्य इति अवस्था जायते। पूर्वम् उः भवति, उभि भवति। इतोनुम् धातोः तत्र इकारस्य पूर्वम् इति संज्ञायां जातायाम् इतोनुम् धातु तत्र नुम् भवति। तेन नकारस्य अनुस्वारे परसवर्णे च कृते उम्भ इति अवस्था जायते। तो उम्भ त्रि उम्भ तुमुम् उम्भ तव्य इत्यवस्थायाम् आर्धात् कश्येड् बलादि सूत्रेण इडागमे सति अत्र उम्भि त्रि
उम्भितुम उम्भितव्य इति अवस्था जायते। अत्रापि त्रि तुम तव्य एतेषाम् आर्धातुकत्वात् अत्रापि सार्धातुकार्धातुको इति सूत्रेण भकारस्य स्थाने अत्र गुणः स्यात्। भकारस्य स्थाने कः गुणः स्यात् अत्र? यतोहि भकारस्य ओष्ठस्थानं वर्तते, अत्र गुणः ओकारः स्यात्। अबादेशे सति तत्र भिन्नमेव रूपं स्यात्। उम्भिता उम्भितुम् उम्भितव्यम् इति रूपं न स्यात्। तस्माद्धेतोः तत्र भकारस्य व्यञ्जनस्य गुणः नस् भवेत् इति कृत्वा अत्र इग्रहणं क्रियते। इग्रहणस्य सत्वात् अत्र इकः अभावात् अत्र गुणः न प्रवर्तते। तेन उम्भिता उम्भितम् उम्भितव्यम् एतानि रूपाणि निष्पद्यन्ते। एवं अत्र त्रीणि प्रयोजनानि इग्रहणस्य भगवता भाष्यकारेण दर्शितानि सन्ति। अत्र प्रश्नः उदेति यत् किं वास्तविकतया एतानि प्रयोजनानि सन्ति वा, अथवा केवलं तत्र प्रयोजनानि एतानि भवितुम् अर्हन्ति इति प्रदर्शयितुम् अयं विचारः सञ्जातः। भगवान् भाष्यकारः सम्यक्तया अत्र विचारयति। किम् आकार निवृत्त्यर्थं तावत् प्रयोजनमस्ति न वा? तत्र भगवान् भाष्यकारः कथयति आकार निवृत्त्यर्थेन तावन्नार्थः। अर्थात् यत् प्रयोजनम् आकार निवृत्त्यर्थम् इग्रहणं करणीयम् इति दत्तं वर्तते तद् वस्तुतः समीचीनं नास्ति। कथम्? आचार्य प्रवृत्तिर्ज्ञापयति न आकारस्य गुणः भवति यदयम् आतोनुपसर्गेकः इति ककारम् अनुबन्धं करोति। कथं कृत्वा ज्ञापकम्? कित्करणे एतत् प्रयोजनं किति आकारलोपो यथा स्यात् यदि च आकारस्य गुणः स्यात् कित्करणम् अनर्थकं स्यात्। गुणे कृते द्वयोः अकारयोः पररूपेण सिद्धं रूपं स्यात् गोधः कम्बरदः इति पश्यति तु आचार्यः न आकारस्य गुणो भवति इति ततः ककारम् अनुबन्धं करोति। अत्र एवमस्ति गां ददाति कम्बलं ददाति इति विग्रहे आतोनुपसर्गेकः इति सूत्रेण कौ प्रत्ययः भवति। अत्र उपपत्ति इति सूत्रेण समासः समासस्य प्रातिपदिक संज्ञायां जातायाम् अत्र तत्र सुबुलुकी सति गो दा अ कम्बल द अ इत्यवस्थायाम् आतो लोप इति च इति सूत्रेण आकारस्य लोपे वर्ण सम्मेलने कृते सति गोदाः कम्बलदः इत्येवं भूतानि रूपाणि निष्पद्यन्ते। किन्तु अत्र किं स्यात्? अत्र उच्यते चेत् अत्र आकारस्य गुणः स्यात् तर्हि ह्रस्वः भवेत्। तेन गोद अ कम्बल द अ इत्यवस्थायाम् अतो गुणे इति सूत्रेण पररूपे कृते सति गोदः कम्बलदः इति रूपयोः सिद्धिः स्वयमेव स्यात्। अत्र कित्करणस्य आवश्यकता नास्ति। तच्च कित्करणं व्यर्थीभूय ज्ञापयति यत् आकारस्य गुणः न भवति। तत्र एकः नियमः वर्तते वैयाकरण सिद्धान्ते यत् ज्ञापकं तदेव वरं स्वांशे चरितार्थं वचन सिद्धि फलमन्यत्र। अत्र ज्ञापकं किं वर्तते? आतोनुपसर्गः कित्करणं किं ज्ञापयति? आकारस्य गुणः न भवति इति ज्ञापयति। अनेन ज्ञापनेन किं जातं? यदा आकारस्य गुणः न स्यात् तर्हि तत्र कित्करणम् आतोलोप च सूत्रेण आकारस्य लोपाय चरितार्थं भवति। येन लोप तत्र स्वांशे चरितार्थता जायते। फलसिद्धिः भवति गोदाः कम्बलदः एवं रूपेण एतेषां प्रयोगाणां सिद्धिः जायते। फलमन्येन अन्यत्रापि यत्रापि तत्र आकारान्तात् अनुपसर्गात् आकारान्तात् यत्र क प्रत्ययः भवति तेषां सर्वत्र आकारस्य लोपे कृते सति तानि रूपाणि सर्वाणि सिद्ध्यन्ति। एवं तत्र अन्यत्रापि फलं सिद्ध्यते। एवं रूपेण ककारस्य अनुबन्धस्य अत्र सत्त्वात् इत्थं ज्ञायते यत् आकारस्य गुणः न भवति। फलतः आकार निवृत्त्यर्थं यत् इग्रहणस्य प्रयोजनं प्रदर्शितं वर्तते तत् प्रयोजनं न भवितुमर्हति।
एवमेव संध्यक्ष निवृत्त्यर्थम यत् प्रयोजनं दत्तं वर्तते ग्रहणस्य तदपि तत् तर्कसंगतं नास्ति। कथं नास्ति? अत्र भगवान् भाष्यकारः कथयति उपदेश सामर्थ्या संध्यक्षरस्य गुणो न भविष्यति। यतो हि ग्लै हर्षक्षये म्लै म्लाने इति धातोः यत् अत्र ऐकारः उपदेशे वर्तते ग्लै इत्येव रूपेण म्लै इति रूपेण, तो एवं भूतः निर्देशः कथं विहितः वर्तते? यतो हि अत्र ग्लै इत्यस्थाने ग्लेव इति निर्देशः स्यात्, मिले इत्येव निर्देशः स्यात्, तेनापि तत्र लाघवं स्यात्। किं लाघवं स्यात्? प्रक्रिया लाघवं स्यात्। तत्र गुणविधानस्य आवश्यकता न भवेत्। तो गुणविधान रूपा या प्रक्रिया अत्र अधिका वर्तते सा समाश्रिता न भवेत् इति कृत्वा तत्र तादृशं लाघवम्। तो तादृशं लाघवम् उपेक्ष्य अत्र यत् ऐकारः उपदेशे विहितः वर्तते ग्लैरूपः म्लैरूपः अनेन ज्ञायते यत् संध्यक्षरस्य गुणः न भवति। तो उपदेश सामर्थ्यादेव इत्थम् अस्माभिः ज्ञायते। तेन अत्र गुणस्य आवश्यकता न भवति। यदा गुणः न स्यात् तर्हि अत्र इग्रणस्य प्रयोजनमपि न वर्तते। एवं रूपेण एतस्यापि निराकरणं भगवता भाष्यकारेण विहितम्। तृतीयं यत् प्रयोजनं दत्तं वर्तते व्यञ्जननिवृत्त्यर्थेनापि नार्हः, एतदपि तत्र एतत् प्रयोजनमपि शोभनं नास्ति, तर्कसङ्गतं नास्ति। कथम्? आचार्यप्रवृत्तिर्ज्ञापयति न व्यञ्जनस्य गुणो भवति यदयं जनेर्ड शास्ति, जनेर्डं शास्ति इति रूपेण तत्र कथितं वर्तते। किमेतस्य तात्पर्यम्? तत्र डा प्रत्ययः भवति जनेरडः इति सूत्रेण, तेन तत्र पङ्कजः या अत्र प्रयोगः वर्तते उपसर्जः मन्दुरजः, उपसरात् जातः उपसर्जः, मन्दुरात् जातः मन्दुरजः। अत्र यदा ड प्रत्ययः न क्रियते तर्हि अप्रत्ययः स्यात्। तो उपसर्जन आ एव रूपेण स्यात्, एव मन्दुरजन अ इति स्यात्। अत्र नकारस्य स्थाने अकारे गुणे कृते सति उपसर्ज अ मन्दुरज अ इत्यत्र अतो गुणि सूत्रेण पररूपे कृते सति अत्र उपसर्जः मन्दुरजः इति रूपयोः सिद्धिः स्यात् स्वयमेव। पुनः अत्र डित्करणं किमर्थं? तद् डित्करणं व्यर्थीभूय ज्ञापयति यद् व्यञ्जनस्य गुणः न भवति। एवं रूपेण अत्रापि व्यञ्जननिवृत्त्यर्थमपि तत्र एतस्य आवश्यकता नास्ति, अर्थात् इग्रहणस्य आवश्यकता नास्ति। फलतः अत्र इग्रहणस्य यानि प्रयोजनानि अत्र दत्तानि सन्ति आकारनिवृत्त्यर्थं, संध्यक्षरनिवृत्त्यर्थं, व्यञ्जननिवृत्त्यर्थं, एतानि सर्वाणि प्रयोजनानि भगवता भाष्यकारेण निराकृतानि सन्ति। तर्हि किम् अन्यत् प्रयोजनम् इग्रहणस्य भवितुमर्हति इति प्रश्नः उदेति। भगवान् भाष्यकारः पुनः अपि समादधाति यत् पूर्वम् अस्माभिः कात्यायन द्वारा प्रदर्शितानि यानि प्रयोजनानि आकारस्य निवृत्त्यर्थं, संध्यक्ष निवृत्त्यर्थं, व्यञ्जन निवृत्त्यर्थं यानि प्रयोजनानि इग्रहणस्य दत्तानि तेषां निराकरणम् अस्माभिः यद्विहितं तद् वस्तुतः केवलं तादृशतर्क प्रदर्शनमात्रमेव। वस्तुतः एतानि ज्ञापकानि न सन्ति। अर्थात् अत्र आतोनुसर्गेकः इति कित्करणेनापि तथा ज्ञापयितुं तत्र नार्हामः। एवमेव तत्र सामर्थ्यादपि तत्र कल्पनां कर्तुं नार्हामः। तथैव डित्करणमपि तत्र यद् डित्करणं यद् ज्ञापयति संध्यक्षरस्य व्यञ्जनस्य गुणः न भवति, एतत् ज्ञापनं तत्र न भवितुमर्हति। कथं न भवितुमर्हति? कथम् एतेषां तादृशं स्वरूपं भवितुमर्हेत्? एतानि प्रयोजनानि सन्त्येव। एतदपि
विचारयति सर्वं भगवान भाष्यकार नैतानि सन्ति ज्ञापकानि यत्तावुच्यते कित् करणं ज्ञापकम् आकारस्य न गुणो भवति उत्तरार्थमेतस्यात् तुन्दशोकयोः परिमृजापनुदो। अर्थात आतोनुपसर्गे का इति करणं व्यर्थं नास्ति। कथं व्यर्थं नास्ति? यतो हि तस्यैव क प्रत्ययस्य तुन्दशोकयोः परिमृजापनुदोः इति सूत्रे तस्य आवृत्ति भवति। तत्र कृतकरणम् आवश्यकं वर्तते किंगिति च इति सूत्रेण तत्र गुणस्य निषेधार्थं। यतो हि तुन्दं परिमृजति शोकं परिनुदति इत्यत्र तुन्दपरिमृजः शोकापनुदः इति एवं भूताः प्रयोगाः जायन्ते। तत्र कित्करणं न चेत् स्यात् तर्हि अत्र पुगन्तलब्धि सूत्रेण गुणे सति अत्र तत्र परिमृजः इति रूपं न स्यात्, तुन्दपरिमृजः इति रूपं न स्यात्, शोकपरिनुदः इति रूपं न स्यात्। तेषां तत्र प्रयोजनानां सिद्धये तत्र कित्करणम् आवश्यकं भवति। भगवान् भाष्यकारः अपरमपि प्रयोजनं वदति यत् तर्हि गापोष्टक इत्यनन्यार्थं ककारानुबंधं करोति। अर्थात गापोष्टक इत्यत्रापि यत् कित्करणं वर्तते तत् कित्करणं तत्र लोपार्थमेव वर्तते, तस्य अन्यत् किमपि प्रयोजनं नास्ति। तादृशं टक इत्यत्र यत् कित्करणं वर्तते तेन ज्ञायते यत् आकारस्य गुणः न भवति, अन्यथा अत्रापि तत्र गापोष्टक इत्यत्र कित्करणम् अनर्थकं स्यात्। अनेन ज्ञायते यत् आकारस्य गुणनिवृत्त्यर्थम् अत्र इग्रहणम् आवश्यकं भवति। एवमेव यदप्युच्यते उपदेशसामर्थ्यात् सन्ध्यरक्षस्य गुणो न भवति इति यदि यत् सन्ध्यक्षरस्य प्राप्नोति तत्तदुपदेशसामर्थ्यात् बाध्यते आयादेशोऽपि तर्हि न प्राप्नुवन्ति नैष दोषः यं विधिं प्रति उपदेशः अनर्थकः स विधिर्बाध्यते यस्तु विधिर्निमित्तमेव नासौ वा बाध्यते गुणं च प्रत्युपदेशो अनर्थकः आयादीनां पुनर्निमित्तमेव। उपदेश सामर्थ्य संरक्ष गुणो न भवति इति एतदपि एतत् यत् कथनं वर्तते तत्समीचीनम् अस्ति न वा इति तावत् भगवता भाष्यकारेण विचार्यते। अत्र भगवान कथयति यत्र ग्लै म्लै इत्यत्र ऐ उच्चारण सामर्थ्यात् यै इत्यत्र एवं रूपेण ग्लै एवं रूपेण म्लै रूपेण उपदेशे यत् ऐकारस्य कथनं वर्तते तादृश उच्चारण सामर्थ्यात् उपदेश सामर्थ्यात् सन्ध्यक्षरस्य गुणः न भवति इति भगवान् कथयति। तत्र एकः प्रश्नः उदेति यत् सन्ध्यक्षरस्य यत् यत् प्राप्नोति तत् सर्वम् उपदेशसामर्थ्यात् बाध्यते आहोषित न बाध्यते चेत् सर्वं बाध्यते तर्हि किं स्यात्, न बाध्यते तर्हि किं स्यात् इत्यपि कश्चन प्रश्नः। एतस्मिन् विषये उच्यते यतो हि तत्र ज्ञापकं सामान्यापेक्षं विशेषापेक्षं भवति। सामान्यापेक्ष ज्ञापके यद् यत् तस्मिन् विषये प्राप्यते तत्सर्वं तेन बाध्यते सामर्थ्येन इति सामान्यापेक्षं ज्ञापकम्। विशेषापेक्षं ज्ञापकं भवति यस्मिन् विषये व्यर्थता तस्मिन् विषये ज्ञापकता भवति, अन्यस्मिन् विषये न भवति इति विचारः आगच्छति। अत्र सामान्यापेक्षकं ज्ञापकं चेत् स्वीक्रियते तर्हि अत्र किं स्यात्, तर्हि अत्र सर्वस्यापि विषये अत्र निषेधः स्यात्। तेन एचो यवा यावः इति सूत्रेण ए ओ अयौ इत्यस्थाने अय अव आय आव एते ये आदेशाः प्राप्नुवन्ति तेपि आदेशाः सामर्थ्यात् बाधिताः स्युः, अर्थात् तेपि न भवेयुः। अतः सामर्थ्यकथनमपि भवतां शोभनं नास्ति। यतो हि तेषां विधानाय तद्वर्तते एव, तत्सूत्रमेव कथं स्यात् अन्यथा। भाष्यकारः एतस्मिन् विषये कथयति
यम विधिं प्रति उपदेशः अनर्थकः स विधिर्बाध्यते। एतस्य किं तात्पर्यम्? एतस्य तात्पर्यं भवति यत् यः उपदेशः तत्र कृतः वर्तते तस्य विधेः विधाने सति सः उपदेशः चेत् अनर्थकः भवति तर्हि सः विधिः बाध्यते। यथात्र ग्लै म्लै हर्षक्षये इति स्वरूपं वर्तते, तत्र ऐ उच्चारण अतेव विहितं वर्तते, येन तत्र आयादेशे सति ग्लायति म्लायति इति रूपं तयोः स्यात्। अत्र गुणः चेत् स्यात् तर्हि ग्लयति म्लयति इति रूपं स्यात्। तत्र ऐ एवं रूपेण यद् उपदेशकथनं वर्तते तद् व्यर्थं स्यात्। अनेन ज्ञायते यत् गुणविषये ऐ इत्येवं रूपं यत् उच्चारणं वर्तते उपदेशे तद् व्यर्थं स्यात्। फलतः उच्चारण सामर्थ्यात् गुणविधिः बाध्यते। किन्तु अत्र एचो यवायावः इति सूत्रे एचः अत्र निमित्तत्वेन उद्देश्यत्वेन अत्र विहिताः सन्ति। अत्र निमित्तत्वेन तस्य सत्त्वात् तत्र तेषां यः उपदेशः वर्तते सः व्यर्थः न भवति, यतोहि निमित्तत्वेन तस्य ग्रहणात्, अन्यथा एचो यवा इति सूत्रमेव व्यर्थं स्यात्। अतः तत्र अयादीनां प्रति अयादीन् प्रति एतस्य ए ओ अयौ एतेषां यद् उच्चारणं वर्तते तद् व्यर्थं न भवति। अतएव भाष्यकारः तथैव समाधाति, यस्य तु विधेर्निमित्तमेव नासौ बाध्यते, गुणं च प्रति उपदेशः अनर्थकः, आयादीनां पुनर्निमित्तमेव। अतः आयादीनां विधाने तत्र उपदेशामर्थ्यात् तेषां बाधा न भवति। अनेन ज्ञायते यत् उच्चारण तत्र उपदेश सामर्थ्यात् यत् कथनं वर्तते तेषां तथा बाधनाय यत्र उपदेश सामर्थ्यात् तथा बाध्यते, तथापि तदर्थं तत्र ग्रहणं सार्थकमेव वक्तुं शक्यते। यदप्युच्यते जनेर् ड वचनं ज्ञापकं न व्यञ्जनस्य गुणो भवति इति, सिद्धे विधि आरभ्यमाणो ज्ञापकार्थो भवति, न च जनेर् गुणेन सिद्ध्यति, कुतो एतत् जनेर् गुण उच्यमाने अकारः भवति, न पुनः एकारो वा स्यात् ओकारो वा। अत्र जनेर् ड वचनं ज्ञापकं भवति यत् कथनं वर्तते यत् न व्यञ्जनस्य गुणो भवति इति ज्ञापकम् अपि न भवति। कथं? सिद्धे विधि आरभ्यमाणः ज्ञापकार्थः भवति। तो सिद्धे सति आरभ्यमाणः या विधि सः ज्ञापकार्थः भवति। न च जनेः गुणेन सिद्ध्यति। अत्र जनधातोः अत्र ड प्रत्यय कृते सति अत्र गुण विधानेन अत्र सरसजः मन्दुरजः इत्येषां रूपाणां सिद्धिः न भवति। कथं न भवितुमर्हति? अत्र जनेः गुणः उच्यमानः अकारो भवति, न पुनः एकारो वा उकारो वा इति। अत्र जनः घटकः यः नकारः वर्तते तत्र गुणः स्यात्। किं गुणः स्यात्? अकारः एव गुणः भवति। एकारः ओकारो वा गुणः न स्यात्। तर्हि कथं भूतः अकारः स्यात्? अत्रोच्यते आन्तर्यतः आर्धिमात्रिकस्य व्यञ्जनस्य मात्रिकः अकारः भविष्यति। मात्रिकः अकारः कथं भविष्यति? यतोहि अत्रापि स्थानेन्तरतमः इति सूत्रं स्यात्। अत्र स्थानेन तत्र तु सम्बन्धः न भवितुमर्हति। अतः अत्र प्रमाणकृतम् आन्तर्यं स्यात्। तो प्रमाणकृतमपि आन्तर्यं कथं स्यात्? यतोहि अत्र अर्धमात्रिकः नकारः भवति व्यञ्जनस्य अर्धमात्रिकत्वात्। यः विधेयः अकारः स तु मात्रिका। तो अत्र कथं तस्य विधानं भवितुमर्हति? यतोहि भगवान् भाष्यकारः कथयति आन्तर्यतः अर्धमात्रिकस्य व्यञ्जनस्य मात्रिकः अकारः भविष्यति। कथं भविष्यति? प्रमाणकृतमपि आन्तर्यं तादृशं नास्ति। तथापि तथा कल्प्यते। किंच कल्प्यते? यत्
तत्र एकमात्राधिकराहित्यम, तो एकमात्राधिकराहित्यम तत्र मात्रिके अकारेपि विद्यते, अर्धमात्रिके नकारेपि विद्यते। तो तादृशम आंतर्यम आदाय नकारस्य स्थाने मात्रिकः अकारः भवति इति एतस्य तात्पर्यम्। भाष्यकारः पुनः कथयति एवमपि अनुनासिकः प्राप्नोति, यतो हि नकारः अनुनासिकः भवति, तस्य स्थाने तत्र अनुनासिकः अकारः स्यात्। यद्यपि एतत् कथनमपि सम्यक् न रोचते। कथं? यतो हि अकारः विधेयः वर्तते, तत्र अकारः यादृशः उच्चरितः तादृशमेव तस्य विधानं भवितुमर्हति। यतो हि अणुदिसवर्णश्चाप्रत्ययः इति सूत्रे विधीयमानः अण एव स्वसवर्णस्य संज्ञकः भवति। अत्र तु विधीयमानः अकारः, तर्हि कथं तस्य अनुनासिकत्वं स्यात्, अर्थात विधेय विधानम अनुनासिकस्य अकारस्य कथं स्यात्। तर्हि यदा अनुनासिकः अकारः भवितुमेव नार्हति, तर्हि एवमपि अनुनासिकः प्राप्नोति इति भाष्यकारस्य यद् वचनं वर्तते तस्य संगतिः कथं स्यात् इत्यपि प्रश्नः भवितुमर्हति। एतस्मिन् विषये उच्यते यद्यपि तत्र अनेन विचारेण अर्थात अणुदिसवर्णश्चाप्रत्यय इति सूत्रस्य तत्र अप्रवृत्त्या विधीयमानः यः आकारः तेन अनुनासिकस्य ग्रहणं न भवितुमर्हति। किन्तु गुणाः अभेदकाः इति पक्षमादाय अथवा जातिपक्षमादाय अनुनासिकस्यापि अकारस्य प्राप्तिः भवितुमर्हति इति धिया एवमपि अनुनासिकः प्राप्नोति इति भागवतः भाष्यकारस्य कथनं वर्तते। तेन भाष्यवचनस्य सार्थकता भवितुमर्हति। तर्हि तस्य स्वरूपस्य सिद्धिः कथं स्यात्? प्रयोगे तत्र अनुनासिकः अकारः श्रुतः स्यात्। भगवान् भाष्यकारः प्रतिपादयति पररूपेण शुद्धोपनिषत्। अत्र जनघटकः यः तत्र जन इत्यत्र नकार घटकः यः अकारः अनुनासिकः, तत्र अप्रत्ययस्य अकारः अनुनासिकः, उभयोः स्थाने यत् पररूपं स्यात् तत्र अनुनासिकः एव अकारः पररूपेण सिद्धः भवति। तेन मन्दुरजः उपसर्जः इत्यत्र अनुनासिकः अकारः एव श्रुतः स्यात्। एवं रूपेण अत्र दोषः आगच्छति, दोषः नैव आगच्छति। फलतः अत्र ड विधानमपि तत्र ज्ञापकं न भवितुमर्हति इति प्रतिपादयति। तदा उच्यते भगवता भाष्यकारेण एवं तर्हि गमेरप्ययं डो वक्तव्यः। तो गमेरयं डो वक्तव्यः इति कथनस्य किं तात्पर्यं? कथं ड प्रत्ययः स्यात् गमधातोः? तत्र जनेरडा इत्यस्य सूत्रस्य पश्चादेव अन्येभ्योऽपि दृश्यते इति सूत्रं वर्तते। तेन सूत्रेण अत्र गमधातोरपि ड प्रत्ययः भवति। अत्र यदा गमधातोः ड प्रत्ययः भवति तो ड प्रत्ययस्य अभावे अत्र अप्रत्ययः स्यात्। ड प्रत्ययः न चेत् क्रियते, तर्हि गम अ इत्यवस्थायां मकारस्य गुणे सति ग अ इति स्यात्। अत्र यदा गम अ इत्यवस्थायां यदा गुणविधानं स्यात् तर्हि किं गुणविधानं स्यात्? तत्र अकार गुणविधानं न भवितुमर्हति। कथं? मकारस्य ओष्ठस्थानं वर्तते, उपपद्मानीयानाम् ओष्ठः, तेन मकारस्य स्थाने ओकारः गुणः स्यात्। ओकारस्य गुणस्य सत्वात् अत्र गवः इति रूपं स्यात्। तत्र यथा तत्र अग्रे गाः इति रूपं भवति, एवं रूपेण तत्र तादृशं विधानं स्यात्, अर्थात् तत्र ओकारः स्यात्। तो ओकारस्य तत्र सत्वात् तादृशं यद् रूपम् अभीष्टं रूपं वर्तते तस्य सिद्धिर्न स्यात्, अतः इग्रहणम् आवश्यकम्। एतदर्थम् अत्र इग्रहणं क्रियते। तो एवं रीत्या
भगवता भाष्यकारेण अत्र उपपादितं यत् आकार निवृत्त्यर्थं संध्यक्षर निवृत्त्यर्थं व्यंजन निवृत्त्यर्थं यानि प्रयोजनानि दत्तानि सन्ति तत्र आकार निवृत्त्यर्थम् अपि ग्रहणम् आवश्यकं वर्तते। संध्यक्ष निवृत्त्यर्थं यद्यपि सम्यक्तया उपदेशसामर्थ्यादेव तस्य परिकल्पनं विहितम् अस्मात् हेतोः संध्यक्ष निवृत्त्यर्थं यद्यपि तादृशं सम्यक् प्रयोजनं न तिष्ठति तथापि व्यंजन निवृत्त्यर्थम् आकार निवृत्त्यर्थं यत् प्रयोजनं कात्यायनेन अत्र दत्तं वर्तते तत् ग्रहणस्य बहुत्वमर्हति। एवं रूपेण भगवता भाष्यकारेण अत्र प्रतिपादितम्। अत्र पुनः अपि एका शंका तत्र आयाति यदि इग्रहणं क्रियते द्यौः पन्थाः सह इमम् एतेपि इकाः प्राप्नुवन्ति। अर्थात यत्र यत्र गुणस्य विधानं भवति वृद्धे विधानं भवति तत्र सर्वत्र इकः इत्यस्य उपस्थितिः भवति इति एको गुणवृद्धि इति सूत्रस्य स्वरूपं वर्तते। गुणोर्नाम अत एङ् इति वृद्धिर्नाम आत ऐ औ इति। अर्थात यत्रापि ह्रस्व अकारस्य एकारस्य ओकारस्य विधानं भवति तत्र सर्वत्र इकः इति पदस्य तस्मिन् तत्र अकार विधायके एकार विधायके ओकार विधायके इति सूत्र उपस्थितिः स्यात् तेन इकः स्थाने एव अकारः स्यात् एकारः स्यात् ओकारः स्यात्। एवं रूपेण तत्र यत्र दीर्घाकारस्य विधानं वर्तते ऐकारस्य विधानं वर्तते औकारस्य विधानं वर्तते तत्रापि इकः इति पदस्य उपस्थितिः स्यात्। तेन किं भवेत् द्यौः पन्थाः सह इमम् एतेषां रूपाणां सिद्धिः न स्यात्। कथं रूपसिद्धिर्भवति अत्र विचार्यते। अत्र दिव शब्दः भवति। अत्र दिव्यति इति दिव् अत्र किप् प्रत्ययः क्रियते दिविति रूपं जायते। तो दिव् इत्यत्र सुप्रत्यये सति दिवसु इत्यवस्थायां दिव औत् इति सूत्रेण वकारस्य औ इति आदेशः भवति। यण् सति द्यौ इति रूपं जायते सकारस्य ऋत्वविसर्गे सति द्यौः इति रूपं सिद्ध्यति। एवं पथिन शब्दः वर्तते तत्रापि प्रातिपदिकसंज्ञायां जातायां सुविभक्तौ सत्यां तत्र पथिन स इत्यवस्थायां तत्र पथि मथि विभुक्षामात् इति सूत्रेण अत्र आत्ते सति तत्र अनन्तरं तत् थोन्था इत्यनेन थाद् इति आदेशे तत्र पन्था स इति अवस्था भवति सकारस्य ऋतुः पन्था इति जायते। एवं तत् शब्दात् त्यदादीनां सूत्रेण अत्ते तकारस्य सकारे सः इति रूपम् इमम् इत्यत्रापि तत् अतो गुणे इत्यादि रूपं सर्वं जायते। अर्थात् द्यौ इत्यत्र औकारस्य विधानं पन्था इत्यत्र सः इत्यत्र इमत्तस्य अकारस्य विधानं भवति। तो अत्र अकारस्य यत्र विधानं तत्र गुणस्वरूपं भवति। औकारस्य यत्र विधानं तत्र तावत् वृद्धेः स्वरूपं तिष्ठति। फलतः अत्र दिवौति सूत्रे पथि मथि ऋभुक्षामात् इति सूत्रे त्यदादि नामः इति सूत्रे अमिपूर्व इत्यादि सूत्रे सर्वत्र इकः इति पदस्य उपस्थितिः स्यात्। अत्र इकः अभावात् अत्र एतेषां सूत्राणां प्राप्तिरेव न स्यात् तर्हि एते प्रयोगाः तत्र न सिद्धाः स्युः। फलतः अत्र इग्रहणं तत्र आवश्यकं नास्ति इति वक्तुं शक्यते। तदा उच्यते तत्र संज्ञया विधाने नियमः इति वार्तिककारः प्रतिपादयति। एतस्मिन् प्रश्ने संज्ञया ये विधीयन्ते तेषु नियमः एतस्य तात्पर्यं किम्? अर्थात यत्र गुण इति संज्ञया गुणस्य विधानं वृद्धि इति संज्ञया वृद्धेर विधानं तत्रैव इकः इति पदम् उपतिष्ठते। अत्र किमस्ति?
अत्र दिव औत इति सूत्रेण औकारस्य विधानं वृद्धिपदेन नास्ति इति औतपदेन वर्तते। एव पथि मथि ऋभुक्षामात् इति सूत्रेण आकारस्य विधानं यद् भवति तत्र आत् इति पदेन भवति, वृद्धि इति पदेन न भवति। एवं सः इत्यत्र इमम् इत्यत्र यत्र अकारस्य विधानं तत्र अ इति पदेन भवति, न तु गुणपदेन भवति। अतः अत्र इकः इति पदस्य उपस्थितिः न भवितुमर्हति। संज्ञा ये विधीयन्ते तेषु नियमः इति कथ्यते। अत्र पुनः तत्र शंका भवति। संज्ञया ये विधीयन्ते तेषु नियमः एवं भूतं किमपि वाक्यं सूत्ररूपं वार्तिकरूपं महाभाष्यरूपं वा किमपि नास्ति। महाभाष्यरूपं तु वक्तुं शक्यते एतद् वाक्यमेव। तर्हि प्रश्नः उदेति संज्ञया ये विधीयन्ते तेषु नियमः किम् एतत् वाक्यम् अत्र स्वीकरणीयं वा? एवं भूतः नियमः भवेत्। यतोहि नियमस्य अभावे तत्र तादृशं विधानं न भवितुमर्हति। यतोहि लक्षणेनैव सर्वाणि तत्र उदाहरणानि साध्यन्ते। तादृशं किमपि लक्षणं नास्ति। अत्र एकः इति पदं तत्र आगच्छतु वा अत्र नागच्छतु वा एवं रूपेण कश्चन नियमः नास्ति। अयं नियमः यः भवता तत्र कथितः वर्तते भाष्यकारेण संज्ञया ये विधीयन्ते तेषु नियमः, तर्हि एतत् अयं नियमः वक्तव्य तत्र कथनीयः वा न वा कथनीयः इति तत्र विचारः भवति। अतः भगवान् भाष्यकारः कथयति किं वक्तव्यमेतत्। भगवान् भाष्य विचारः भवति यदा कश्चन नियमः नास्ति तर्हि एवं स्वरूपं कथम् आगच्छेत्। यद् गुणपदेन गुणस्य विधानं वृद्धिपदेन वृद्धेर विधानं तत्रैव अयं नियमः आगच्छति। को गुणवृद्धिरूपः अन्यत्र नागच्छति। एतस्य ज्ञानं कथं स्यात्? अत्र उच्यते किमुच्यते? गुणवृद्धि ग्रहण सामर्थ्यात्। यतोहि नहि कथम् अनुच्यमानं गम्यते तत्र गुणवृद्धि ग्रहण सामर्थ्यात्। पुनरपि शंका जायते सूत्रे तु तादृशं तत्र स्वरूपं नास्ति। इको गुणवृद्धि एवं यत्र गुणविधानं भवति यत्र वृद्धिविधानं भवति तत्र इकः इति पदम् उपतिष्ठते। एवं रूपेण तत्र स्वरूपं सूत्रस्य वर्तते। गुणपदेन गुणस्य विधानं वृद्धिपदेन यत्र वृद्धेः विधानं तत्र एकः पदम् आगच्छेत्। एवं रूपेण तत्र नियमः कश्चन नास्ति। तर्हि कथं तत्र स्वरूपं तादृशं भवेत्? उच्यते गुणवृद्धि ग्रहण सामर्थ्यात्। तत्र गुणवृद्धिपदयोः अत्र ग्रहणं भवति। तद् ग्रहण सामर्थ्यात् तथा कल्पते। कथं पुनरन्तरेण गुणवृद्धिग्रहणम् इको गुणवृद्धि स्याताम्? यतोहि अत्र गुणपदस्य वृद्धिपदस्य अतिरिक्ततया तथा विधानं नास्ति, तथा तत्र कथनं नास्ति, उपदेशः नास्ति। तर्हि कथम् अयम् अर्थः गच्छेत्? तत्र उच्यते प्रकृतं गुणवृद्धिग्रहणम् अनुवर्तते। प्रकृतं नाम प्रकृतसूत्र अर्थात् इको गुणवृद्धि इति सूत्रे गुणवृद्धिग्रहणम् अनुवर्तते। क्व प्रकृतं? वृद्धिरादैच अदें गुणः। तो वृद्धिरादैच अदें गुणः इति सूत्रयोः उपदेशः एतस्मात् सूत्रात् पूर्वं वर्तते। फलतः ताभ्यां सूत्राभ्याम् अत्र गुणवृद्धि पदे अनुवर्तेत। तो तेन अनयोः तत्र ग्रहणं तादृशं भवति। अत्र प्रश्नः उदेति एकः, तत्र अनुवृत्तिर्नाम किम्? तत्र अनुवृत्तिः अर्थात् एतस्मिन् सूत्रेऽपि गुणवृद्धिपदयोः उच्चारणं करणीयम्, अन्यद्वा किमपि करणीयं भवति। यतु अत्र ग्रहणं भवति। ग्रहणमित्यस्य किं तात्पर्यम्? अर्थात् इको गुणवृद्धि इति सूत्रस्य यः अर्थः वर्तते तस्मिन् अर्थे अनयोः पदयोः समावेशः भवति। तो समावेशः कथं स्यात्?
तयोः पदयोः अत्र स्मृतिर्भवति वा उच्चारणं भवति वा अथवा किमपि अन्यद्वा भवति कथम अनुवृत्तिरु एतस्य स्वरूपं किं वा स्यात् तत्र व्याकरणशास्त्रे एकं सूत्रं वर्तते स्वरितेनाधिकारः यत्र स्वरित प्रतिज्ञा भवति स्वरितत्वं यत्र ज्ञाप्यते तस्यैव सूत्रस्य पदस्य वा तत्र अधिकारः भवति अन्यस्य न भवति अधिकारो भवति तत्र अनुव्रतनमपि जायते यतोहि तादृशं तस्य स्वरूपं भवति स्वरितेनाधिकारः स्वरितत्वयुक्तं शब्दस्वरूपम् अधिकृतं बोध्यम् अधिकृतं बोध्यम् इत्यस्य किं तात्पर्यम् उच्यते तावत् वस्तुतः अत्र अधिकृतं बोध्यं नाम तस्मिन् अर्थविशिष्टे वाक्ये एतत् अनुवर्त्यमानं पदं तत्र तस्मिन् अर्थे तस्य सूत्रविशेषस्य शक्तिं बोधयति अत्र इको गुण तत्र गुणवृद्धि इति पदे तत्र अनुवर्तेते अतः अत्र इको गुणवृद्धि इति यद् वाक्यं तत् गुणवृद्धि शब्दाभ्यां यत्र गुणवृद्धि विधीयेते तत्र इकः इति षष्ठ्यन्तं पदम् उपतिष्ठते इत्यर्थे शक्तं भवति अर्थात् तत्र शक्त्यनुमानं भवति अनुवर्तमानं यत् पदं यस्मिन् वाक्यविशेषे सूत्रे सम्बध्यते तस्मिन् वाक्ये तत्र तादृशी शक्तिः परिकल्प्यते अर्थात् शक्त्यनुमानं तत्र जायते यतो हि स्मृतः तत्र न भवति स्मृतस्य शाब्दबोधाभावात् उच्चरितः एव शब्दः प्रत्यायको भवति नानुच्चरितः इति अस्माकं सिद्धान्तः यथा स्मृतः मोदकः तत्र उदर संपूर्ति विषये शक्तः न भवति एवमेव स्मृतः शब्दः तत्र अर्थबोधकः न जायते इति एषः सिद्धान्तः अर्थात् यानि इन्द्रियाणि स्वविषयं यदा साक्षात् कुर्वन्ति तदैव तेन तेन इन्द्रियेण तस्य विशेष साक्षात्कारः भवति श्रवणेन्द्रियेणैव शब्दस्य साक्षात्कारः भवति तदैव तेन शब्देन अर्थबोधः जायते इति नियमः स्मृतः यः शब्दः स श्रोतेन्द्रिय विषयः न भवति इति कृत्वा तस्मात् अर्थबोधोऽपि न जायते इति प्राद्धान्ता वर्तते वैयाकरणानां फलतः अत्र शब्दबोधः न भवितुमर्हति अतः शक्त्यनुमानमेव तत्र क्रियते यदा गुणवृद्धि तत्र अदे गुणः इति सूत्रेण इति सूत्रात् वृद्धिरादिसूत्रात् गुणवृद्धि पदयोः अत्र अनुवर्तनं भवति तदा एतत् सूत्रम् इको गुणवृद्धि इति सूत्रं गुणवृद्धिशब्दाभ्यां यत्र गुणवृद्धि विधीयेते तत्र इकः इति षष्ठ्यन्तं पदमुपतिष्ठते इति अर्थे सक्तं भवति इति एतस्य तात्पर्यम् आगच्छति तो स्वरितत्व प्रतिज्ञा बलात् स्वरितत्व प्रतिज्ञां किं करोति तस्मिन् अर्थे तत् शब्द घटित या तत् सूत्र घटित या तद् वाक्य घटितं यद् वाक्यं तन्निष्पद्यते अतएव तत्र तद् वाक्यं तत्र संपूर्ण अर्थस्य बोधकं जायते यतोहि यस्य पदस्य वाक्यस्य वा यस्मिन् अर्थे शक्ति भवति तेन वाक्येन पदेन वा तस्यैव अर्थस्य बोधः जायते अन्यथा न भवति एतदेव अनुवर्तन स्वरूपम् एतस्य वर्तते अतः अत्र अनुवर्तनं भवति वृद्धिरादैः इति पदेन वृद्धिपदस्य अदे गुणः इति गुणप्रदेन इत्येव अत्र उक्तं वर्तते यदि तद् अनुवर्तते अदे गुणो वृद्धि च अदेङ अत्र अयं विचारः यतो हि अग्रे वर्तते तत्र भूयान् समयः स्यात् अतः अत्रैव यः अनुवर्तनसिद्धान्तः अस्माभिः प्रदर्शितः अयं सिद्धान्तः मम नास्ति अस्माकं समेषां तत्र वैयाकरणानाम् एषः सिद्धान्तः तेनैव सिद्धान्तेन सर्वत्र निर्णयः क्रियते अतएव तत्र लघुसिद्धान्तकौमुद्यां सिद्धान्तकौमुद्यां यदुक्तं वर्तते
यत सूत्रेषु अदृष्टं पदं सूत्रान्तरात् अनुवर्तनीयं सर्वत्र एतस्य तात्पर्यमेव तादृशं वर्तते। तो सूत्रेषु अदृष्टं पदं सूत्रान्तरात् तस्य अनुवर्तनम् अर्थात् तस्य सूत्रस्य यः अर्थः वर्तते तस्मिन् अर्थविषये अनुवर्तमानं पदं तत्र तात्पर्यं ग्राह्यति यत् एतत् सूत्रम् एतत् पद घटितार्थे शक्तं वर्तते। तो एवं रूपेण तात्पर्य बोधना एव तादृशम् अनुवर्तनं तत्पदम् अनुवर्तमानं पदं भवति। अत्र एवं भूतः सिद्धान्तः अस्माकं वर्तते, अन्यथा तत्र शाब्दबोधः एव न स्यात् इत्येव उक्त्वा अद्य विरम्यते। सर्वेषां भवतां स्वागतं, सर्वेभ्यो धन्यवादः वितीर्यते। तत्र सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।